इंटर फर्स्ट इयर 14 सेक्शन संस्कृत शब्दाः द्वयोः शब्दयोः अन्त लिंग वचनमात्र निर्देश सहितं रूपाणि लिखत। पुंलिंग शब्दाः अकारान्तः पुंलिंगः रामशब्दः विभक्तिः प्रथमा विभक्तिः संबोधन प्रथमा विभक्तिः द्विवि द्वितीया विभक्तिः त्रुवि तृतीया विभक्तिः चावि चतुर्थी विभक्तिः पंवि पंचमी विभक्तिः शावि षष्ठी विभक्तिः सावि सप्तमी विभक्तिः। एकवचनं रामः हे राम रामं रामेण रामाय रामात् रामस्य रामे। द्विवचनं रामौ हे रामौ रामौ रामाभ्यां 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 रामयोः रामयोः। बहुवचनं रामाः हे रामाः रामान् रामैः रामेभ्यः रामेभ्यः रामानां रामेषु। अकारान्तः पुल्लिङ्गः रामशब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा विभक्तिः रामः रामौ रामाः संबोधन प्रथमा विभक्तिः हे राम हे रामौ हे रामाः। द्वितीया विभक्तिः रामं रामौ रामान्। तृतीया विभक्तिः रामेण रामाभ्यां रामैः। चतुर्थी विभक्तिः रामाय रामाभ्यां रामेभ्यः। पंचमी विभक्तिः रामात् रामाभ्यां रामेभ्यः। षष्ठी विभक्तिः रामस्य रामयोः रामानां। सप्तमी विभक्तिः रामे रामयोः रामेषु। इकारान्तः पुंलिङ्गः कविशब्दः विभक्तिः प्रथमा विभक्तिः प्रावि संबोधन प्रथमा विभक्तिः संप्रावि। द्वितीया विभक्तिः द्विवि तृतीया विभक्तिः त्रुवि चतुर्थी विभक्तिः चावि पंचमी विभक्तिः पंवि षष्ठी विभक्तिः शावि सप्तमी विभक्तिः सावि। एकवचनं कविः हे कवे कविं कविना कवये कवेः कवेः कवौ। द्विवचनं कवि हे कवी कवी कविभ्यां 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 कवयोः कवयोः। बहुवचनं कवयः हे कवयः कवीन् कविभिः कविभ्यः कविभ्यः कवीनां कविषु। इकारान्तः पुंलिङ्गः कविशब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा विभक्तिः कविः कवी कवयः संबोधन प्रथमा विभक्तिः हे कवे हे कवी हे कवयः। द्वितीया विभक्तिः कविं कवी कवीन्। तृतीया विभक्तिः कविना कविभ्यां कविभिः। चतुर्थी विभक्तिः कवये कविभ्यां कविभ्यः। पंचमी विभक्तिः कवेः कविभ्यां कविभ्यः। षष्ठी विभक्तिः कवेः कवयोः कवीनां। सप्तमी विभक्तिः कवौ कवयोः कविषु। उकारान्तः पुंलिङ्गः भानुशब्दः विभक्तिः प्रावि प्रथमा विभक्तिः संप्रावि संबोधन प्रथमा विभक्तिः द्विवि द्वितीया विभक्तिः त्रुवि तृतीया विभक्तिः चावि चतुर्थी विभक्तिः पंवि पंचमी विभक्तिः शावि षष्ठी विभक्तिः सावि सप्तमी विभक्तिः। एकवचनं भानुः हे भानो भानुं भानुना भानवे भानोः भानोः भानौ। द्विवचनं भानु हे भानु भानु भानुभ्यां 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 भान्वोः भान्वोः। बहुवचनं भानवः हे भानवः भानून् भानुभिः भानुभ्यः भानुभ्यः भानूनां भानुषु। उकारान्तः पुंलिङ्गः भानुशब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा विभक्तिः भानुः भानु भानवः संबोधन प्रथमा विभक्तिः हे भानो हे भानु हे भानवः। द्वितीया विभक्तिः भानुं भानु भानून्। तृतीया विभक्तिः भानुना भानुभ्यां भानुभिः। चतुर्थी विभक्तिः भानवे भानुभ्यां भानुभ्यः।
पंचमी विभक्तिः भानोः भानुभ्यां भानुभ्यः षष्ठी विभक्तिः भानोः भान्वोः भानूनां सप्तमी विभक्तिः भानौ भान्वोः भानुषु ऋकारान्तः पुंलिङ्गः धातृशब्दः विभक्तिः प्रावि प्रथमा विभक्तिः संप्रावि संबोधन प्रथमा विभक्तिः द्विवि द्वितीया विभक्तिः त्रुवि तृतीया विभक्तिः चावि चतुर्थी विभक्तिः पंवि पंचमी विभक्तिः शावि षष्ठी विभक्तिः सावि सप्तमी विभक्तिः एकवचनं धाता हे धातः धातारं धात्रा धात्रे धातुः धातुः धातरि द्विवचनं धातारौ हे धातारौ धातारौ धातृभ्यां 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 धात्रोः धात्रोः बहुवचनं धातारः हे धातारः धातॄन् धातृभिः धातृभ्यः धातृभ्यः धातॄणां धातृषु ऋकारान्तः पुल्लिङ्गः धातृशब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः धाता धातारौ धातारः संबोधन प्रथमा विभक्तिः हे धातः हे धातारौ हे धातारः द्वितीया विभक्तिः धातारं धातारौ धातॄन् तृतीया विभक्तिः धात्रा धातृभ्यां धातृभिः चतुर्थी विभक्तिः धात्रे धातृभ्यां धातृभ्यः पंचमी विभक्तिः धातुः धातृभ्यां धातृभ्यः षष्ठी विभक्तिः धातुः धात्रोः धातॄणां सप्तमी विभक्तिः धातरि धात्रोः धातृषु ओकारान्तः पुंलिङ्गः गोशब्दः विभक्तिः प्रावि प्रथमा विभक्तिः संप्रावि संबोधन प्रथमा विभक्तिः द्विवि द्वितीया विभक्तिः त्रुवि तृतीया विभक्तिः चावि चतुर्थी विभक्तिः पंवि पंचमी विभक्तिः शावि षष्ठी विभक्तिः सावि सप्तमी विभक्तिः एकवचनं गौः हे गौः गां गवा गवे गोः गोः गवि द्विवचनं गावौ हे गावौ गावौ गोभ्यां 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 गवोः गवोः बहुवचनं गावः हे गावः गाः गोभिः गोभ्यः गोभ्यः गवां गोषु ओकारान्तः पुंलिङ्गः गोशब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः गौः गावौ गावः संबोधन प्रथमा विभक्तिः हे गौः हे गावौ हे गावः द्वितीया विभक्तिः गां गावौ गाः तृतीया विभक्तिः गवा गोभ्यां गोभिः चतुर्थी विभक्तिः गवे गोभ्यां गोभ्यः पंचमी विभक्तिः गोः गोभ्यां गोभ्यः षष्ठी विभक्तिः गोः गवोः गवां सप्तमी विभक्तिः गवि गवोः गोषु स्त्रीलिंग शब्दाः आकारान्तः स्त्रीलिंगः सीता शब्दः विभक्तिः प्रावि प्रथमा विभक्तिः संप्रावि संबोधन प्रथमा विभक्तिः द्विवि द्वितीया विभक्तिः त्रुवि तृतीया विभक्तिः चावि चतुर्थी विभक्तिः पंवि पंचमी विभक्तिः शावि षष्ठी विभक्तिः सावि सप्तमी विभक्तिः एकवचनं सीता हे सीते सीतां सीतया सीतायै सीतायाः सीतायाः सीतायां द्विवचनं सीते हे सीते सीते सीताभ्यां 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 सीतयोः सीतयोः बहुवचनं सीताः हे सीताः सीताः सीताभिः सीताभ्यः सीताभ्यः सीतानां सीतासु आकारान्तः स्त्रीलिंगः सीता शब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः सीता सीते सीताः संबोधन प्रथमा विभक्तिः हे सीते हे सीते हे सीताः
द्वितीया विभक्तिः सीतां सीते सीताः तृतीया विभक्तिः सीतया सीताभ्यां सीताभिः चतुर्थी विभक्तिः सीतायै सीताभ्यां सीताभ्यः पंचमी विभक्तिः सीतायाः सीताभ्यां सीताभ्यः षष्ठी विभक्तिः सीतायाः सीतयोः सीतानां सप्तमी विभक्तिः सीतायां सीतयोः सीतासु इकारान्तः स्त्रीलिङ्गः मतिशब्दः विभक्तिः प्रावि प्रथमा विभक्तिः संप्रावि संबोधन प्रथमा विभक्तिः द्विवि द्वितीया विभक्तिः त्रुवि तृतीया विभक्तिः चावि चतुर्थी विभक्तिः पंवि पंचमी विभक्तिः शावि षष्ठी विभक्तिः सावि सप्तमी विभक्तिः एकवचनं मतिः हेमते मतिं मत्या मत्यै मतये मत्याः मतेः मत्याः मतेः मत्यां मतौ द्विवचनं मति हेमति मती मतिभ्यां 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 मत्योः मत्योः बहुवचनं मतयः हेमतयः मतीः मतिभिः मतिभ्यः मतिभ्यः मतीनां मतिषु इकारान्तः स्त्रीलिङ्गः मतिशब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः मतिः मती मतयः संबोधन प्रथमा विभक्तिः हेमते हेमती हेमतयः द्वितीया विभक्तिः मतिं मती मतीः तृतीया विभक्तिः मत्या मतिभ्यां मतिभिः चतुर्थी विभक्तिः मत्यै मतये मतिभ्यां मतिभ्यः पंचमी विभक्तिः मत्याः मतेः मतिभ्यां मतिभ्यः षष्ठी विभक्तिः मत्याः मतेः मत्योः मतीनां सप्तमी विभक्तिः मत्यां मतौ मत्योः मतिषु एकारान्तः स्त्रीलिङ्गः नदी शब्दः विभक्तिः प्रथमा विभक्तिः प्रावि प्रथमा विभक्तिः संप्रावि संबोधन प्रथमा विभक्तिः द्विवि द्वितीया विभक्तिः त्रुवि तृतीया विभक्तिः चावि चतुर्थी विभक्तिः पंवि पंचमी विभक्तिः शावि षष्ठी विभक्तिः सावि सप्तमी विभक्तिः एकवचनं नदी हे नदी नदीं नद्या नद्यै नद्याः नद्याः नद्यां द्विवचनं नद्यौ हे नद्यौ नद्यौ नदीभ्यां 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 नद्योः नद्योः बहुवचनं नद्यः हे नद्यः नदीः नदीभिः नदीभ्यः नदीभ्यः नदीनां नदीषु ईकारान्तः स्त्रीलिङ्गः नदी शब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः नदी नद्यौ नद्यः संबोधन प्रथमा विभक्तिः हे नद्यौ हे नद्यः द्वितीया विभक्तिः नदीं नद्यौ नदीः तृतीया विभक्तिः नद्या नदीभ्यां नदीभिः चतुर्थी विभक्तिः नद्यै नदीभ्यां नदीभ्यः पंचमी विभक्तिः नद्याः नदीभ्यां नदीभ्यः षष्ठी विभक्तिः नद्याः नद्योः नदीनां सप्तमी विभक्तिः नद्यां नद्योः नदीषु ऊकारान्तः स्त्रीलिङ्गः वधू शब्दः विभक्तिः प्रावि प्रथमा विभक्तिः संप्रावि संबोधन प्रथमा विभक्तिः द्विवि द्वितीया विभक्तिः त्रुवि तृतीया विभक्तिः चावि चतुर्थी विभक्तिः पंवि पंचमी विभक्तिः शावि षष्ठी विभक्तिः सावि सप्तमी विभक्तिः एकवचनं वधूः हे वधो वधूं वध्वा वध्वै वध्वाः वध्वाः वध्वां द्विवचनं वध्वौ हे वध्वौ वध्वौ वधूभ्यां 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 वध्वोः वध्वोः बहुवचनं वध्वः हे वध्वः वधूः वधूभिः वधूभ्यः वधूभ्यः वधूनां
वधूषु ऊकारान्तः स्त्रीलिङ्गः वधूशब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः वधूः वध्वौ वध्वः संबोधन प्रथमा विभक्तिः हे वधो हे वध्वौ हे वध्वः द्वितीया विभक्तिः वधूं वध्वौ वधूः तृतीया विभक्तिः वध्वा वधूभ्यां वधूभिः चतुर्थी विभक्तिः वध्वै वधूभ्यां वधूभ्यः पंचमी विभक्तिः वध्वाः वधूभ्यां वधूभ्यः षष्ठी विभक्तिः वध्वाः वध्वोः वधूनां सप्तमी विभक्तिः वध्वां वध्वोः वधूषु नपुंसकलिंग शब्दाः अकारान्तः नपुंसकलिंगः वनशब्दः विभक्तिः प्रावि प्रथमा विभक्तिः संप्रावि संबोधन प्रथमा विभक्तिः द्विवि द्वितीया विभक्तिः त्रुवि तृतीया विभक्तिः चावि चतुर्थी विभक्तिः पंवि पंचमी विभक्तिः शावि षष्ठी विभक्तिः सावि सप्तमी विभक्तिः एकवचनं वनं हे वना वनं वनेन वनाय वनात् वनस्य वने द्विवचनं वने हे वने वने वनाभ्यां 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 वनयोः वनयोः बहुवचनं वनानि हे वनानि वनानि वनैः वनेभ्यः वनेभ्यः वनानां वनेषु अकारान्तः नपुंसकलिङ्गः वनशब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः वनं वने वनानि संबोधन प्रथमा विभक्तिः हे वन हे वने हे वनानि द्वितीया विभक्तिः वनं वने वनानि तृतीया विभक्तिः वनेन वनाभ्यां वनैः चतुर्थी विभक्तिः वनाय वनाभ्यां वनेभ्यः पंचमी विभक्तिः वनात् वनाभ्यां वनेभ्यः षष्ठी विभक्तिः वनस्य वनयोः वनानां सप्तमी विभक्तिः वने वनयोः वनेषु इकारान्तः नपुंसकलिङ्गः वारिशब्दः विभक्तिः प्रावि प्रथमा विभक्तिः संप्रावि संबोधन प्रथमा विभक्तिः द्विवि द्वितीया विभक्तिः त्रुवि तृतीया विभक्तिः चावि चतुर्थी विभक्तिः पंवि पंचमी विभक्तिः शावि षष्ठी विभक्तिः सावि सप्तमी विभक्तिः एकवचनं वारि हे वारे हे वारि वारि वारिना वारिने वारिनः वारिनः वारिनि द्विवचनं वारिणी हे वारिणी वारिणी वारिभ्यां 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 वारिनोः वारिनोः बहुवचनं वारीनि हे वारीनि वारीनि वारिभिः वारिभ्यः वारिभ्यः वारीनां वारिषु इकारान्तः नपुंसकलिङ्गः वारिशब्दः विभक्तिः एकवचनं द्विवचनं बहुवचनं प्रथमा विभक्तिः वारि वारिनि वारीनि संबोधन प्रथमा विभक्तिः हे वारे हे वारि हे वारिनि हे वारीनि द्वितीया विभक्तिः वारि वारिनि वारीनि तृतीया विभक्तिः वारिना वारिभ्यां वारिभिः चतुर्थी विभक्तिः वारिनः वारिने वारिभ्यां वारिभ्यः चतुर्थी विभक्तिः वारिने वारिभ्यां वारिभ्यः पंचमी विभक्तिः वारिनः वारिभ्यां वारिभ्यः षष्ठी विभक्तिः वारिनः वारिनोः वारीनां सप्तमी विभक्तिः वारिनि वारिनोः वारिषु उकारान्तः नपुंसकलिङ्गः मधुशब्दः विभक्तिः प्रावि प्रथमा विभक्तिः संप्रावि संबोधन प्रथमा विभक्तिः द्विवि द्वितीया विभक्तिः त्रुवि तृतीया विभक्तिः चावि चतुर्थी विभक्तिः पंवि पंचमी विभक्तिः शावि षष्ठी विभक्तिः सावि सप्तमी विभक्तिः मधु एकवचनं मधु हे मधु हे मधो मधु मधुना मधुने मधुनः मधुनः
मधु मधुनी। द्विवचनं मधुनी हे मधुनी मधुनी मधुभ्यां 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 मधुनोः मधुनोः। बहुवचनं मधूनि हे मधूनि मधूनि मधुभिः मधुभ्यः मधुभ्यः मधूनां मधुषु। उकारान्तः नपुंसकलिङ्गशब्दः मधुशब्दः। उकारान्तः नपुंसकलिङ्गः मधुशब्दः। विभक्तिः एकवचनं द्विवचनं बहुवचनं। प्रथमा विभक्तिः मधु मधुनी मधूनि। संबोधन प्रथमा विभक्तिः हे मधु हे मधु हे मधुनी हे मधूनि। द्वितीया विभक्तिः मधु मधुनी मधूनि। तृतीया विभक्तिः मधुना मधुभ्यां मधुभिः। चतुर्थी विभक्तिः मधुने मधुभ्यां मधुभ्यः। पंचमी विभक्तिः मधुनः मधुभ्यां मधुभ्यः। षष्ठी विभक्तिः मधुनः मधुनोः मधूनां। सप्तमी विभक्तिः मधुनि मधुनोः मधुषु।